अखिलजगल्सृष्टिस्थितिसंहारमूलम् परमं परापरमानन्दं परात्मानं वरदमहं प्रणतोऽस्मि सन्दतं रामम् महितकडाक्षविक्षपितामरशुचं रहितावधिसुखमिन्दिरा मनोहरं श्यामलम् जडामगुडोज्ज्वलं चापशरकोमलकराम्बुजं प्रणतोऽस्म्यहं रामम् भुवनकमनीयरूपमीडितं शतरविभा सुरभीष्टप्रदं शरणदं सुरपादपमूलरचितनिलयनं सुरसञ्चयसेव्यम् प्रणतोऽस्म्यहम् भवकानन भवदहन नामधेयं भवभङ्गज भवमुखदैवतं देवं दनुजपतिकोटिसहस्रविनाशनम् मनुजाकारं हरिं प्रणदोऽस्म्यहं रामं भवभावनाहरं भगवत्स्वरूपिणं भवभीविरहितम् मुनिसेवितं परं भवसागरतरणाङ्कृपोतकं नित्यं भवनाशयानिशं प्रणतोऽस्म्यहं रामं गिरिश गिरिसुता हृदयाम्बुजवासं गिरिनायकधरं गिरिपक्षारिसेव्यम् सुरसञ्चयदनुजेन्द्रसेवितपादम् सुरपमणिनिभम् प्रणतोऽस्म्यहं रामम् परदारार्थपरिवर्जितमनीषिणां परपूरुषगुणभूतिसन्तुष्टात्मनां परलोकैकहितनिरतात्मनां सेव्यं परमानन्दमयम् प्रणतोऽस्म्यहम् स्मित सुन्दर विकसित वक्त्राम्भोरुहम् स्मृतिगोचरमसिदाम्बुदकलेवरम् सितपङ्कज चारुनयनम् रघुवरम् क्षितिनन्दिनीवरम् प्रणदोऽस्म्यहम् रामम् जलपात्रौघस्थित पोले सकलचराचरजन्दुकलुल्लिल् परिपूर्णात्मानमद्वयमव्ययमेकम् परमम् परापरम् प्रणतोऽस्म्यहं रामम् विधिमाधव शम्भुरूपभेदेन गुणत्रितयविराजितम् केवलम् विराजन्दम् त्रितशमुनिजनस्तुतमव्यक्तमजम् क्षितिजामनोहरम् प्रणतोऽस्म्यहं रामम् कलेवरं जन्मनाशादिहीनं चिन्मयं जगन्मयं निर्मलं धर्मकर्माधारमप्यनाधारं निर्मममात्मा रामं प्रणतोऽस्म्यहं रामम्